अत वेदोक्तरात्रिसूक्तम् रात्रिव्यख्यदायते पोरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो अधिता ओर्वप्रा अमर्त्या निवतो देव्यो उद्वताः ज्योतिषाद्बाधते तमाः निरुस्वसा आरमस्कृतोषसं देव्या आयते अपेदुहासते तमाः सा नो अद्यजस्या भजन्यथेजामन्न विक्ष्महि वृक्षेण वा सतिं वजाः निग्रामा आसो अविक्षत निपद्बन्ध निपक्षिणाः निश्येन सश्चिदर्थिनाः यावजा आवृक्या अमृकं यवजस्थेन मोर्म्ये अधा अनुसुतरा भव उपामापेपेशोत्तमः कृष्णं व्यक्तमस्थित तुषारुणे वाजातज उपाधेगा इवाकारं दृढेष्वदोहितर्दिवः रात्रिस्तोमन्न जिज्ञुषे जगदम्बार्पणमस्तु। अथ नवदुर्गास्तोत्रम्। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। सर्वं जगदम्बार्पणमस्तु।